यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानम्। सं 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 संहारमूर्तिं शिरमुकुटजटा शेखरं चन्द्रबिम्बम्। दं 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 दीर्घकायं विकृतनखमुखं चोद्वरोमं करालम्। पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालम्। रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालम्। घं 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 घोषघोषं घग घग घटितं घर्घरं घोरनादम्। कं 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 कालपासं दृक दृक दृकितं ज्वालितं कामदेहम्। तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालम्। लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालम्। धुं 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 धूम्रवर्णं स्फुटविकटमुखं भास्करं भीमरूपम्। रुं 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 रुण्डमालं रवितनुनियतं ताम्रनेत्रं करालम्। नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालम्। वं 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 वायुवेगं नतजनसदयं ब्रह्मपारं परन्तम्। खं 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 खड्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपम्। चं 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 चलित्वा चल चल चलिता चालितं भूमिचक्रम्। मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालम्। सं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजम्। मं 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 महान्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यम्। यं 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 भूतनाथं किलि किलि किलितं बालकेलिप्रदानम्। अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालम्। खं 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 खड्गभेदं विषममृतमयं कालकालं करालम्। क्षं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानम्। हौं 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 कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पम्। वं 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 बाललीलं प्रणमत सततं भैरवं क्षेत्रपालम्। सं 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 सिद्धयोगिं सकलगुणमखं देवदेवं प्रसन्नम्। पं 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 पद्मनाथं हरिहरनयनं चन्द्रसूर्याग्निनेत्रम्। ऐं ऐं ऐश्वर्यनाथं सततभयहरं पूर्वदेवं स्वरूपम्। रौं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालम्। हं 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 हंसयानं हसितकलहकं युक्तयोगाट्टहासम्। धं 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 नेत्ररूपं शिरमुकुटजटाबन्धबन्धाग्रहस्तम्। तं तं टङ्कानादं त्रिदशलटलटं कामगर्वापहारम्। भ्रुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम्। इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुःखनाशं सुरभयहरणं डाकिनी शाकिनीनाम्। नस्येद्दिव्याग्रसर्पौ हुतवः सलिले राज्यसंसस्य शून्यम्। सर्वा नश्यन्ति दूरं विपद इति भृशं चिन्तनात् सर्वसिद्धम्। भैरवस्याष्टकमिदं षण्मासं यः पठेन्नरः स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्धूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहम्। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिकापेनलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम्। इति तीक्ष्णदंष्ट्रकालभैरवाष्टकं सम्पूर्णम्।